संस्कृत साहित्येषु कुंभदर्शनम। कुंभ कुत्सितम उम्भयति दूरीकरोतीति कुंभम। जो कुत्सित कलुषित अर्थात पापमय विचारों को दूर करे वही कुंभ है। इस प्रकार ऊर्जा रूप अमृतत्व अमृत कुंभ या महाकुंभ के रूप में जाना जाता है। इसका निदर्शन स्कंद पुराण, भगवत पुराण, पद्म पुराण, रामायण, महाभारत आदि ग्रंथों में प्राप्त होता है। व्यवहार में देखा जाता है कि प्रातःकालीन सूर्य की गर्मी अर्थात इंफ्रारेड संदर्भित ऊर्जा से विभिन्न प्रकार के शारीरिक मानसिक रोगों का निदान होता है। वस्तुतः ऊर्जा ही अमृत है तथा जीवन का आधार है, क्योंकि अमृत का कार्य व्यक्ति के शारीरिक एवं मानसिक संचार को सुगम एवं सक्रिय कर आनंदातिरेक करना है। सूर्योदय के समान अलग अलग समय में विभिन्न ग्रह नक्षत्रों के संक्रमण से निश्चित स्थान पर विशेष ऊर्जा एकत्र उपलब्ध होती है। यह ऊर्जा ब्लैक बॉडी अर्थात पृथ्वी की ओर जाती है, क्योंकि कार्बन के मात्रा की अधिकता के कारण ऊर्जा का प्रत्यावर्तन नहीं होता है, उसको अवशोषित कर लिया जाता है। इसी तरह कुंभ के समय एक विशेष योग में विशेष स्थल अर्थात नदी तट पर इस तरह के योग बनते हैं, तो वहाँ ऊर्जा का अर्थात इंफ्रारेड आदि प्रकाशीय तरंगों का घनात्मक और विशुद्ध गुणात्मक संचार होता है। यह संचार इतना अधिक होता है कि यह विशेष स्थल कुंभ हेतु उपयुक्त माना जाता है। कुंभ, पूर्ण कुंभ एवं महाकुंभ इसी आधार पर निर्धारित किया गया है। कुंभ के ये अमृत अर्थात ऊर्जा वहाँ उपस्थित व्यक्तियों को लाभान्वित करती है। वहाँ उपस्थित व्यक्तियों को अमृत रूप निर्मल तरंगीय ऊर्जा प्राप्त होती है, जिसके फलस्वरूप शरीर में चयापचय की गति उद्दीप्त होकर नवीन स्फूर्ति प्रदान करती है, प्रफुल्लित और सक्रिय बनाती है, रोग प्रतिरोधक क्षमता को सबल करती है, फलस्वरूप स्वास्थ्य तथा आयु में गुणात्मक वृद्धि करती है। उपर्युक्त कथनों से वैज्ञानिक सिद्धांतों के आधार पर सिद्ध होता है कि उस विशेष काल में स्नान से अमृत का पान का फल प्राप्त होता है। यदि भिन्न भिन्न कुंभ में स्नान करता है तो वह व्यक्ति आनंदमय हो जाता है, ऊर्जावान हो जाता है, चिरयुवा रहता है, राष्ट्र के उत्कर्ष के लिए, राष्ट्र के संवर्धन के लिए निरंतर अग्रिम पंक्ति में रहता है और भारतीय संस्कृति का संवाहक बना रहता है। अद्य अहम संस्कृत कार्यक्रमे संस्कृत साहित्येषु कुंभदर्शनम इति विषयम् आश्रित्य किंचित वच्मि। भारतीय परंपरानुसारं मानव जीवनं संगठितं समाजं च सुव्यवस्थितं भवतु इति धिया अनेकाः उपक्रमाः प्रस्तुताः सन्ति। नानाविधैः दुःखैः पीडिताः मनुष्याः त्राणम् इच्छन्ति। सुख शांति समृद्ध्यर्थं नित्यं विविध कर्मणि नियोजिताः भवन्ति। स्वकीय लक्ष्य प्राप्त्यर्थं स्वकीय यथार्थ स्वभावं ज्ञातुं च बहवः उपायाः कुर्वन्ति। तेषु उपायेषु तीर्थयात्रा, गंगास्नानादीनां स्थानम् अत्यन्तं महत्वपूर्णम् अस्ति। एतेषु सर्वेषु कुंभस्य महत्वम् इतोपि अत्यन्तं महद्भवति। कुंभ कुत्सितम् उम्भयति नाम दूरीकरोति इति कुंभम्। यत् कलुषितम् अर्थात् पाप विचारान् दूरीकरोति तस्यैव कुंभाभिधानम्। ऊर्जारूपम् इदम् अमृततत्त्वम् अमृतकुंभ नाम्ना महाकुंभ नाम्ना वा प्रसिद्धम् अस्ति। अस्य विवरणं शास्त्रेषु बहुत्र मिलति, यथा हि स्कंदपुराणे, भागवत पुराणे, पद्म पुराणे, रामायणे तथा महाभारतादि ग्रंथेषु। वयं साक्षिणः यत् व्यवहारे प्रभातवेलायाः सूर्यस्य तापः अर्थात् इंफ्रारेड अवरक्त संबंधी ऊर्जा विविधान् शारीरिकान् मानसिकान् च रोगान् निवारयति। वस्तुतः एषा ऊर्जा एव अमृत नामा विख्याता अस्ति। एषा एव जीवनस्य आधाररूपा अस्ति। यतः अमृतस्य कार्यं कस्यचित् जनस्य शारीरिक मानसिक संचारस्य सक्रियत्वं विधाय तेभ्यः आनंदप्रदानं भवति। सूर्योदय वेलावत् भिन्न भिन्न कालेषु विविध ग्रह नक्षत्राणां संक्रमणेन कस्मिंश्चित् स्थाने एकत्रीभूता विशेष ऊर्जा प्राप्यते। एषा ऊर्जा ब्लैक बॉडी अर्थात पृथ्वीं प्रति गच्छति। यतः पृथिव्यां कार्बन तत्त्वस्य आधिक्य कारणात् ऊर्जायाः प्रत्यावर्तनं नैव जायते, पृथिव्याम् एव अवशोष्यते। तथा च कुंभसमये विशेष योगे एतादृक् योगः विशेष स्थाने अर्थात नदीतीरे निर्मीयते। तदा ऊर्जायाः अर्थात अवरक्तादि प्रकाश तरंगाणां सकारात्मकं शुद्ध गुणात्मकं च संचरणं भवति। एतत् संचरण कारणात् सः स्थान विशेषः कुंभस्य कृते उपयुक्तः मन्यते। अनेन आधारेण कुंभः, पूर्णकुंभः, महाकुंभश्च निश्चीयते। एतत् अमृतम् अर्थात संक्रमणजन्य ऊर्जा तत्र उपस्थितानां जनानां लाभाय भवति।
तत्र उपस्थिताः जनाः अमृतरूपेण तरङ्गशक्तिं प्राप्नुवन्ति। फलतः शरीरे चयापचयस्य गतेः द्विगुणता भवति, नूतनानाम् ऊर्जा च प्रददाति, मनः प्रसन्नं सक्रियं च करोति, रोगप्रतिरोधकशक्तिं सुदृढां करोति। फलतः स्वास्थ्ये आयुषि च गुणात्मक वृद्धिः भवति। वैज्ञानिक सिद्धान्ताधारेण उपर्युक्तवाक्यसिद्धिर्भवति यत् तस्मिन् काले स्नानेन अमृतपानस्य फलप्राप्तिर्भवति। तस्मिन् समये तस्मिन् विशेषस्थाने नदीतटे वा स्नानं विधाय जनाः अलौकिकम् आनन्दं प्राप्नुवन्ति। एतत् आनन्दं स्थिरं दीर्घकालिकं च भवति। एवम् अनुभूयमानेन आनन्देन लोकाः समस्ताः सुखिनो भवन्ति, स्वस्य मानसिक शारीरिक समस्याभ्यः मुक्तिं प्राप्नुवन्ति। कुम्भस्य आरम्भः कथम् इति चेत् एवं कथयितुं शक्यते। सृष्टेः आरम्भे सृष्टिकर्ता भगवान् ब्रह्मा मनसि संकल्पं कृत्वा कश्यप, दक्ष इत्यादीनां सृष्टवान्। तान् मानसिकपुत्रान् आज्ञापितवान् यत् यूयं जनाः सृष्टिम् अवगच्छेयुः। दक्ष प्रजापतेः अनेकाः कन्याः आसन्। कश्यपं प्रजापतिं च विवाहितवान्। दितेः अपत्येन देवाः, अदितेः अपत्येन दैत्याः अभवन्। देवाः स्वर्गेश्वराः जाताः, दैत्याः पातालेश्वराः अभवन्। अनेनापि दानवाः प्रसन्नाः नासन्। तपः कृत्वा शरीरबलप्राप्त्यर्थं प्रयत्नाः आसन्। देवेभ्यः स्वर्गराज्यं हरन्ति स्म। देवराज्यं दूषितं जातं। देवाः विष्णोः शरणं प्रति आगतवन्तः। ईश्वरः तान् राक्षसैः सह सन्धिं कर्तुं समाधानम् अवदत्। तैः नामदैत्यैः सह अमृतार्थं समुद्रं मथ्यताम् इति देवाः निर्देशं कृतवन्तः। दानवाः समुद्रं मथयितुं सज्जाः अभवन्। सुमेरुपर्वतद्वारा मन्थनं कृत्वा वासुकिनागं रज्जुं च निर्मितवान्। समुद्रे भगवान् स्वयं कूर्मरूपं धृत्वा पृष्ठे सुमेरुपर्वतं धारितवान्। समुद्रस्य मन्थने बहवः विषय उद्भूताः, तान् देवासुरेभ्यः ददाति स्म। यदा अमृतकुम्भः प्राप्तवान् तदा तत् गृहीतुं देवदानवौ इच्छन्तौ अग्रे आगतवन्तौ। अस्मिन् विषये तयोर्मध्ये विवादः सञ्जातः। एवं 12 दिनानि दिव्यानि प्राचलत्। देवानां कृते एकः दिवसः मनुष्याणां कृते वर्षस्य समं भवति। अतः 12 वर्षाणि यावत् विवादः अचलत्। एतत् सन्दर्भे शास्त्रेषु प्रमाणं मिलति। यत्र यत्र काश्यपस्य पुत्रौ देवदानवौ अमृतघटविवादे कलशं भूमौ स्थापितवन्तौ तत्र तत्र कुम्भोत्सवः भवति। चंद्र, सूर्य, बृहस्पति, विष्णु अमृतकुम्भं तयोः युद्धात् रक्षितवन्तः। यस्मिन् रासौ सूर्य चंद्र बृहस्पतीनां संयोगः आसीत् तद्वत् 12 वर्षेषु अयं योगः समागच्छति। प्रथमाः 4 कुम्भाः मनुष्यस्य पापविनाशाय भारतभूमौ भवति। 8 लोकेषु प्रोक्तं तत्र देवाः एव गन्तुं शक्नुवन्ति, नान्यः। 4 कुम्भाः विभिन्नस्थानेषु भवन्ति। भारते अमृतकुम्भस्य स्थापनार्थं 4 स्थानानि सन्ति। पुण्यकालसंक्रान्त्या हरिद्वारे उत्तमकुम्भस्य आयोजनं भवति। यदा वृषे बृहस्पतिसूर्यः मकरस्य स्थिते भवति तथा च माघमासे अमावास्या भवति तदा कुम्भः प्रयागे भवति। यदा बृहस्पतिः सूर्यः चन्द्रः सिंहरासौ भवति अमावास्या भवति तदा उज्जयिन्यां क्षिप्रातटे त्राताकुम्भः भवति। यदा बृहस्पतिः चन्द्रः च कर्के भवन् तथा च अमावास्यायाः तिथिः भवति तदा पृथिव्यां गोदावर्यां कुम्भः भवति। संस्कृतसाहित्ये कुम्भस्य दर्शनस्य उल्लेखः बहुषु ग्रन्थेषु प्राप्यते। एषः उल्लेखः मुख्यतया पुराणेषु काव्येषु च विशेषमहत्त्वं वहति। एतेषु कतिपयानि उद्धरणानि अत्र प्रदत्तानि सन्ति। स्कन्दपुराणस्य प्रयागमाहात्म्ये कुम्भस्नानस्य माहात्म्यं वर्णितम् अस्ति। अत्र प्रयागे गङ्गायाः सङ्गमे कुम्भस्य स्नानं मोक्षदायकत्वेन प्रतिपादितम् अस्ति। भागवतपुराणे समुद्रमन्थनकथायां कुम्भस्य उत्पत्तिम् अत्र विष्णुद्वारा अमृतकुम्भस्य संरक्षणं कथं भवति इति वर्णितम् अस्ति। एवमेव वाल्मीकिरामायणे अयोध्याकाण्डे तीर्थस्नानस्य महत्त्वं तथा गङ्गायां पवित्रतायाः उल्लेखः अस्ति। महाभारते तीर्थयात्रायाः महत्त्ववर्णनं क्रमे कुम्भस्नानं पुण्यफलं वर्ण्यते। कुम्भस्नानं मोक्षप्राप्त्यर्थं साधनं भवति इति प्रतिपादितम् अस्ति। अस्मिन् वर्षे महाकुम्भस्य आयोजनं 13 फेब्रुवरीतः 26 फेब्रुवरी पर्यन्तं भविष्यति, यस्मिन् लक्षशः तीर्थयात्रिकाः प्रयागराजस्य गङ्गा यमुना सरस्वती सङ्गमे गङ्गायाः स्नानं करिष्यन्ति।
आध्यात्मिक शुद्ध सांस्कृतिक पर्व एकता रूपेण प्रकृत्या सह भविष्यन्ति। अमृतस्य प्रतीकरूपं कुम्भपर्व अस्ति। अमृतघटस्य सन्दर्भात् कुम्भ इत्युच्यते। एतत् पर्व 12 वर्षेषु भवति, अत एव महाकुम्भ इति कथ्यते। प्रति 6 वर्षेषु अर्धकुम्भस्य आयोजनं दृश्यते। जनानां जीवनम् एकतः ऊर्जायाः सञ्चरणकारणात्, अपरतः पवित्रनदीजलस्य औषधीयगुणानां सेवनेन पूर्णतया अमृतपूर्णम्, ऊर्जितम्, आनन्दयुतं च भवति। भारतीयपरम्परायां कुम्भस्नानम् एवं प्रकारेण निर्धारितम् अस्ति येन एताम् ऊर्जां विभिन्ननदीतटेषु कालान्तरेषु प्राप्नुवन्ति। जनः विविधेषु कुम्भेषु स्नानं करोति चेत् आनन्दयुतः भवति, ऊर्जितः भवति, सः चिरयुवा इव उत्साहयुतः भवति। राष्ट्रोत्कर्षनिमित्तं, राष्ट्रस्य समृद्ध्यर्थं च निरन्तरम् अग्रिमायां पङ्क्तौ तिष्ठति। एवमेव भारतीयसंस्कृतेः स युवा संवाहको भवति इति